नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वति आदौ प्रमुखाः वार्ताः। कल्लडिकोट दुरन्ते बालिकाभ्यः देशस्य अन्तिमोपचारः। तुप्पनाड जुमा मस्जिदे अश्रुपूजां समर्पयितुं जनसहस्राः सन्निहिताः आसन्। अन्तिमवेलायामपि मिलित्वा गाढनिद्रायां बालिकाः। अपायः दौर्भाग्यकरमिति उच्चन्यायालयः। बंग्लादेश राष्ट्रे हिन्दुजनानाम् उपरि प्रवर्तमान प्रतिषेधकार्येषु प्रतिरोधं कर्तुं भारतं हिन्दुजनानां सुरक्षाविषये प्रश्नं कृत्वा विदेशकार्यमन्त्री एस् जयशङ्कर् हिन्दुजनेभ्यः सुरक्षां सुसज्जं करणीयमिति मन्त्री अवदत्। मन्त्रिणः प्रत्युत्तरः कार्यदर्शिनः बंग्लादेश सन्दर्शनात् परमिति सूचना। लोकसभायां लोकतन्त्रीय संविधाने चर्चायै प्रारम्भं कृत्वा रक्षामन्त्री राजनाथ सिंह राज्यसभा अध्यक्षं स्थानपरिवर्तनं कारयितुं स्वीकृतसंविधाप्रक्रमे नाटकीयता वैकारिकरीत्या विषये प्रतिषेधं कृत्वा जगदीप धनकर् पार्लमेंट आक्रमणदुरन्तस्य 23तमवार्षिके आदरं समर्प्य प्रधानमन्त्री नरेन्द्र मोदी। उत्तरप्रदेश विकासपथि 500 कोटी रूप्यकाणां विकासकार्याय प्रारम्भं कृत्वा प्रधानमन्त्री। दुरिताश्वासनिधि गणनाकार्ये उच्चन्यायालयस्य प्रश्नकरणे अपि विमुखतां प्राकट्य राज्यसर्वकारः वयनाड दुरन्तघटनायाम् आगत धनागमकार्ये केवल सार्वकारीयपक्षात् परामर्शं प्राप्तम्। प्रलयविषये तथा कोविड दुरन्ते आगत धनागमगणनाकार्येषु मौनं भजति अधुना सर्वकारः। सर्वकारस्य मौनं 500-200 कोटी रूप्यकाणाम् आगमने। गुरुवायूर्मन्दिरे क्षेत्राचारः अनुवर्तनीयमिति योगक्षेमसभा। एकादशी उदयास्तमय पूजाकार्ये वितिलोमं कृतकार्यम् अङ्गीकर्तुं न शक्यते। त्वरितरीत्या प्रायश्चित्तं करणीयमिति सभाधिकृताः अवदन्। श्रीशङ्कराचार्यर् पौराणिकांशं केवलमिति प्रोक्त मुख्य अर्चकस्य वचने प्रतिषेधमपि रुक्षम्। वार्ताः विस्तरेण। 95 जन्मदिनाचरणस्य मधुरवेलायां मलयाळस्य प्रिय कथाकारः टी पद्मनाभः महोदयाय सांस्कारिककेरळस्य समादरः। गोवा गवर्नर पी.एस्. श्रीधरन् पिळ्ळ कण्णूरस्थ वसतिं सन्दर्श्य कथाकाराय आशंसां न्यवेदयत्। जीवितगन्धीनां कथानां विरचित टी पद्मनाभः 95 वयः प्राप्तवान्। वार्धक्ये सति रचनावैभवं प्रकटयति महोदयः। जन्मदिनेऽस्मिन् प्रियकथारचयिताय आदरम् अर्पयति सांस्कृतिकलोकाः। गोवा राज्यपालः पी.एस्. श्रीधरन् पिळ्ळ प्रातःकाले वसतिं सन्दृश्य जन्मदिनाशंसाः अर्पयत्। 95 वर्षेऽस्मिन्नपि विशेषाचरणं नास्ति। पोताङ्गण्डम् आनन्दभवने स्वामी कृष्णानन्द भारती महोदयेन भवति टी पद्मनाभः। लघुकथाभ्यः कैरळीयकसाहित्ये स्वीयस्थानं सम्मानिताय प्रियरचयिताय जनं दृश्यवाहिन्याः जन्मदिनाशंसाः। वार्तादलं जनम्। पार्लमेंट आक्रमस्य 23तमवार्षिके आदरं समर्प्य प्रधानमन्त्री नरेन्द्र मोदी। सभायां प्रवृत्त विशेषकार्यक्रमे प्रधानमन्त्री नरेन्द्र मोदी उपराष्ट्रपति जगदीप धनकर् लोकसभा स्पीकर ओम बिर्ला इत्यादयः सन्निहिताः आसन्। आक्रमणे वीरमृत्युं प्राप्तवतेभ्यः विशिष्टाः आदराञ्जलिं समर्पितवन्तः। 2000 डिसेम्बर् 13 दिनाङ्के आसीत् दारुणा घटना। आस्वादकेभ्यः दृश्यविस्मयं जनयितुं केरळे राज्यान्तरचलनचित्रमेळा प्रारब्धा। अद्य सायंकाले मुख्यसचिवः पिणराई विजयन् मेळायाः प्रारम्भं करिष्यति।
मेलायाम् उद्घाटनचित्रम् ऐ एम् स्टिल् हियर् प्रदर्शयिष्यति। एतदनु हाङ्काङ्ग्तः निदेशिकायै आङ् हुयी वर्यायै लैफ् टैम् अचीव्मेण्ट् पुरस्कारं मुख्यमन्त्री समर्पयिष्यति। നവവിംശതിതമ കേരള രാഷ്ട്രാന്തരീയ ചലനചിത്രമേളാयै പ്രാരംഭം ജാതം. ചലനചിത്ര പ്രദർശനാനാം സംവാദാനാം ച ഉത്സവായ സായംകാലെ 6:15 തിരുവനന്തപുരം നിശാഗന്ധി സഭാഗാരെ മുഖ്യമന്ത്രി പിണറായി വിജയः ദീപജ്വാലനം करिष्यति। भारतीय चलनचित्ररङ्गस्य अतुल्यप्रतिभां शबाना आस्मिं उद्घाटनकार्यक्रमे मुख्यमन्त्री समादरिष्यति। अभिनयरङ्गे 50 वर्षाणि पूर्तीकुर्वन् अवसरे अस्ति शबाना आस्मिने IFFK आदरम् अर्पयति। हाङ्काङ्ग् देशीयायै चित्रनिदेशिकायै आन् हुयिने मुख्यमन्त्री लैफ् टैम् अचीव्मेण्ट् पुरस्कारं सम्मानयिष्यति। 10 ലക്ഷം रूप्यकाणि शिल्पं च भवति पुरस्कारं। सांस्कृतिकक्षेत्रमन्त्री सजी चेरियान् कार्यक्रमे अध्यक्षः भवति। परम् उद्घाटनचित्रम् ऐ एम् स्टिल् हियर् प्रदर्शयिष्यति। केरळ कलामण्डलस्य नृत्यप्रदर्शनं च भवति अद्य आरभ्य मासस्य अस्य 20 दिनाङ्कपर्यन्तं 15 प्रेक्षकागारेषु प्रचलन् प्रदर्शिन्याम् 68 राष्ट्रेभ्यः सम्मानिताः 77,100 चलनचित्राणि प्रदर्शयिष्यन्ति। राष्ट्रान्तरीय स्पर्धा विभागे 14 तथा मलयाळ सिनेमा टुडे विभागे 12 चित्राणि, इण्डियन् सिनेमा नौ विभागे 7 चलनचित्राणि च प्रदर्शयिष्यन्ति। विश्वचलनचित्र विभागे 63 चित्राणि आयोजितानि सन्ति। राष्ट्रान्तरीय प्रदर्शनेषु प्रेक्षकप्रीतिं समार्जितानि 13 चित्राणि फेस्टिवल् फेवरैट्स् विभागे प्रदर्शयिष्यति। अर्मेनियन् चलनचित्रशताब्देः अङ्गतया 7 चित्राणि कण्ट्री फोकस् विभागे आयोजितानि सन्ति। वार्तादलं जनम्। शबरीशसविधौ सङ्गीतार्चनायै अस्मिन् वारे अपि नादोपासकः शिवमणि। अय्यप्पभक्तेभ्यः नादार्चनं समर्प्य एव अयं कलाकारः सन्निधितः प्रस्थितवान्। निरन्तरं 33-तमवारं शबरीशसविधे दर्शनमकरोत् शिवमणि। शबरिगिरि समागच्छन् अवसरेषु सर्वदा सङ्गीतार्चनं च करोति अयम्। डमरुके शिवमणेः नादोपासना विस्मये करघोषमुखरितं जाता वेदिका। स्वीय जन्मदिने डिसेम्बर् 1 दिनाङ्के प्रतिवर्षं शबरिगिरिं सन्दर्शयति शिवमणि। वर्षेऽस्मिन् दिने तस्मिन् विदेशं गतवान् इत्यतः तिथिपरिवर्तनं जातम्। भविष्यवर्षे मण्डलकाले शबरीशदर्शनं सम्प्रार्थ्य गिरिम् अवरोहन्ति शिवमणि संघः च। वार्तादलं जनम्। वार्ता संस्कृतम् अत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यताम्। शुभं भूयात्।